वेलकम टू ईपीजी पाठशाला भवद्भ्यः स्वागतम् पञ्चमपत्रे पञ्चदश पाठः आरभ्यते अधुना अस्मिन् पाठे मुख्यांशाः भवन्ति उञः इति सूत्रम् ऊ इति सूत्रम् मय उञो वो वा अणोप्रगृह्यस्य अनुनासिकः इत्यादि इत्यादीनां सूत्राणां व्याख्यानं भवति उञः ऊम् अत्र शेखरे अत्र उञ् निपात एव इति वाक्यं विद्यते प्रगृह्यसंज्ञाविधायकेषु इदम् एकं सूत्रं भवति उञः ऊम् इति ईदूदे द्विवचनं प्रगृह्यम् अदसो मात् इत्यादीनि प्रगृह्यसंज्ञाविधायकानि सूत्राणि तत्र कानिचित् सूत्राणि पूर्वस्मिन् पाठे पठितानि सम्बुद्धो शाकल्यस्येतावनार्षे इति पूर्वसूत्रम् अत्र अनेन सूत्रेण उञः निपातस्य प्रगृह्यसंज्ञाविधाय विधीयते उञः इति श्रवणे उञ् इत्ययं प्रत्याहारो वा अथवा वेण्यधातोः क्विबन्तरूपं वा यद्वा निपातो वा इति संशयः उदयात् तत्र शेखरकारः कथयति नायं प्रत्याहारः यदि प्रत्याहारः तर्हि उच् इत्येव वदेत् हकारादीनां प्रगृह्यसंज्ञायां प्रयोजनाभावात् तथा वेण्यधातोः क्विबन्तमपि न लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव इति न्यायात् किन्तु निपातपद अनुवृत्त्या निपात एका जनाङ् इति सूत्रात् निपातपदमनुवर्तते तथा च प्रतिपदोक्तः उकाररूपो निपातः एव अयम् अत्र ञकारः इत् तदेव शेखरकारः आह उञ् निपात एव अयम् इति शेखरे अनन्तरं वाक्यम् उञः ऊम् इत्येकसूत्रत्वे तु शाकल्यग्रहण अननुवृत्तौ ऊ इति इत्येकमेव स्यात् प्रगृह्यसंज्ञाप्रकरणेन प्रगृह्यत्वस्य आदेशस्य च सह विधानात् उ इति विति इति च न स्यात् इत्यादि शेखरग्रन्थस्य तात्पर्यम् उञः ऊम् इत्येकं सूत्रं योगविभागेन उञः ऊ इति योगद्वयं कृतं भाष्ये अन्यथा एकसूत्रत्वे शाकल्यग्रहण अनुवृत्तौ वा अननुवृत्तौ वा इष्टं न सिद्ध्येत् तथा हि यदि शाकल्यग्रहणं नानुवर्तते तर्हि उञः प्रगृह्यसंज्ञा स्यात् तस्य स्थाने ऊ इत्यादेशश्च स्यात् इति सूत्रार्थः तदा उ इति इत्यत्र संहितायां ऊ इति इत्येकविधमेव रूपं सिद्ध्येत् उ इति विति इति रूपद्वयं न सिद्ध्येत् अत्र स्थानिनः उञः विहिता संज्ञा स्थानिवद्भावेन आदेशे सिद्ध्यति ननु किमर्थं स्थानिवद्भावः प्रगृह्यम् इति ऊ इत्यादेशे विशेषणमस्तु तथा च उञः स्थाने प्रगृह्यसंज्ञाविशिष्टः ऊ इत्यादेशः स्यात् इति सूत्रार्थः इति चेत् विधेयस्य उद्देश्येन सम्बन्धः प्रथमोपस्थितः न तु विधेये विधेयान्तरस्य विशेषणत्वेन अन्वयो युक्तः प्रकृते उञः इति उद्देश्यं प्रगृह्यसंज्ञा ऊ आदेशश्च विधेयौ शाकल्यग्रहण अनुवृत्तौ च प्रगृह्यसंज्ञा ऊ आदेशः अनयोरन्यतरः स्यात् इत्यर्थे विकल्पेन ऊ आदेशे तस्य स्थानिवद्भावेन प्रगृह्यसंज्ञया ऊ इति रूपं सिद्ध्यति तदभावे च विति इति रूपद्वयमेव स्यात् उ इति तृतीयं रूपं न सिद्ध्येत् तस्मात् रूपत्रयसिद्धये ऊ इति उ इति विति इत्येवं रूपत्रयसिद्धये योगविभागः आश्रयणीयः एव तत्र इदानीं
योग विभागे कृते प्रथमो योगः उञः इति तत्र विचारः भवति। उञः इति षष्ठ्यन्तानुरोधेन प्रगृह्यपदम् अनुवृत्तं संज्ञापरं संबुद्धौ शागल्यस्य एतावनार्षे इति सूत्रात् शागल्यस्य इतौ अनार्षे इति पदानि अनुवर्तन्ते। तथा च उञः इतौ परे तस्य प्रगृह्यमिति वाचकं पदं वा स्यात् इति सूत्रार्थः। निपात एका जनाङ् इत्यनेन नित्यं प्रगृह्यसंज्ञायां प्राप्ताय विकल्पार्थमिदं सूत्रं तथा च प्राप्तविभाषेयं। तत्र शेखरे एवमस्ति, विकल्प अननुवृत्तौ हि निपात एकेत्येव सिद्धे इदं व्यर्थमेव स्यात् इति। योगविभागे कृते उञः इति सूत्रं, तस्य च उञ् वा प्रगृह्यं स्यात् इति शब्दे परे इति फलितोर्थः। उ इति विति इति रूपद्वयं फलति। यद्यत्र शाकल्यग्रहण अनुवृत्तिः न स्वीक्रियते तर्हि निपात एका जनाङ् इत्यनेनैव प्रगृह्यसंज्ञायां सिद्धायाम् उ इति रूपे सिद्धे उञः इति योगो व्यर्थ स्यात्, तस्मात् प्राप्तविभाषेयम् इति सिद्धान्तः। इदानीम् उ इति द्वितीयो योगः, तत्र शेखरे एवमुक्तम्, ऊ इत्यत्र शाकल्यप्रगृह्यपदयोरसम्बन्धे उञः इत्यर्थाधिकारात् अप्रगृह्यस्यैव आदेशे तस्य इगो यण् इति यणि ऊ इति इत्यस्य असिद्धिः, दीर्घोच्चारणवैयर्थ्य आपत्तिश्च इत्यादि वर्तते। उञः प्रगृह्यं शाकल्यस्य इतौ इत्यनुवर्तते, तथा च उञः इति शब्दे परे प्रगृह्यसंज्ञः ऊ इत्यादेशो वा स्यात् इति सूत्रार्थः। दीर्घः अनुनासिकः उवर्णः ऊ इति, अत्र यदि शाकल्यप्रगृह्यपदयोः अनुवृत्तिः न स्यात् तर्हि को दोषः इति चेत् उञः इत्यनुवर्तते। यद्यपि पूर्वसूत्रे तस्य प्रगृह्यसंज्ञा विहिता, तथापि उद्देश्यत्वेन उपात्तः उञः इति अप्रगृह्यः शब्द एव अनुवर्तते अर्थाधिकारात्। पूर्वसूत्रे यः यादृशः उच्चारितः सः तादृश एव अनुवर्तते, अर्थाधिकारो नाम स एव, शब्दाधिकारो नाम अनुपूर्वीमात्रस्य उपस्थितिः। तथा च प्रकृते अप्रगृह्यस्य उञः स्थाने ऊ इत्यादेशः स्यात् इत्यर्थे उ इति ऊ इति स्थिते इगोयणजि इति यणादेशे विति इत्येव रूपं स्यात्। यदि च तदेव रूपमिष्टं तर्हि उञः इति पूर्वेणैव तत्सिद्धमिति इदं व्यर्थम्। शाकल्यपदमनुवर्तते, प्रगृह्यपदं नानुवर्तत इति स्वीकारेऽपि उञः ऊम् इत्यादेशे कृते यणादेशे दोषः तदवस्थः। प्रगृह्यपदमनुवर्तते, शाकल्यपदं तु नानुवर्तते इति स्वीकारे तु पूर्वसूत्रेण उञः विकल्पेन प्रगृह्यसंज्ञायाम् उ इति प्रकृतिभावसहितमेकं रूपं, प्रगृह्यसंज्ञाभावे च अनेन उञः स्थाने प्रगृह्यसंज्ञः ऊ इत्यादेशो नित्यं स्यात् इत्यर्थकेन ऊ इति सूत्रेण ऊ इत्यन्यच्च रूपमिति रूपद्वयमेव सिद्ध्येत्। विति इति यणादेशसहितं रूपं न सिद्ध्येत्, तस्मात् उभयोर अनुवृत्तिः अत्र आवश्यकी। अनन्तरं शेखरे उक्तम्, अत्र विशिष्टस्य विधिरिति न वाक्यभेदः इति। उञः स्थाने ऊ इत्यादेशः स्यात् स च प्रगृह्यं स्यात् इत्येवं वाक्यभेदेन न सूत्रार्थः वर्ण्यते, किन्तु उञः स्थाने प्रगृह्यसंज्ञः ऊ इत्यादेशः स्यात् इत्येकमेव वाक्यम् इत्यर्थः। अनन्तरं शेखरे वाक्यं, न च प्रगृह्यत्वम् आदेशश्च शाकल्यमते इति तयोरेकप्रयोगे एव प्रवृत्ति स्यादिति वाच्यं। योगविभागसामर्थ्येन शाकल्यमते एव भावाभावकल्पनात् इति। अत्र आशयः, कश्चन आक्षेपः क्रियते, यदि शाकल्यमते उञः प्रगृह्यसंज्ञा, शाकल्यमते एव उञः ऊम् इत्यादेशोऽपि, तर्हि प्रगृह्यसंज्ञा ऊ आदेशश्च
शागल्यस्य इत्यर्थः आयाति तथा च तयोः सन्नियोगशिष्टत्वे इव प्रगृह्यसंज्ञायां सत्यं ऊ आदेशः सर्वदा स्यात् ऊ आदेश अभावे च निपात एकाजनानित्यनेन प्रगृह्यसंज्ञा नित्यं स्यादिति कृत्वा ऊ इति इति रूपद्वयमेव स्यात् विति इति रूपं तु न स्यात् इति कश्चन आक्षेपः तत्र समाधानं यदि रूपद्वयमेव स्यात् तर्हि योगविभागो व्यर्थः उजः ऊ इत्येकेनैव योगेन रूपद्वयसिद्धेः तस्मात् योगविभागसामर्थ्यात् शागल्यमते एव प्रगृह्यसंज्ञायाः अभावः प्रगृह्यसंज्ञाविशिष्टः ऊ आदेशश्च ऊ आदेशरहिता प्रगृह्यसंज्ञा च निपात एकादित्यनेन इति रूपत्रयं सिद्ध्यति अनन्तरं शेखरे वाक्यं वस्तुतः ऊञ अनुवादेन संज्ञादेशयोः सहविधानमेव न्याय्यम् इति अस्य आशयः ऊञः इति प्रथमयोगेन शागल्यमते प्रगृह्यसंज्ञायाः अभावः उच्यते ऊ इति द्वितीययोगेन किं क्रियते ऊञः प्रगृह्यसंज्ञा ऊ आदेशश्च स्यात् इति प्रगृह्यसंज्ञा आदेशयोः सहविधानं क्रियते ऊञः प्रगृह्यसंज्ञा स्यात् चेत् तस्य ऊ आदेशोऽपि स्यादिति यावत् स च ऊ आदेशः स्थानिवद्भावेन प्रगृह्यसंज्ञः तथा च निपात एकादिति सूत्रेण पाणिनिमते ऊञः प्रगृह्यसंज्ञा शागल्यमते प्रगृह्यसंज्ञायाः अभावः शागल्यमते प्रगृह्यसंज्ञा ऊ आदेशश्च इति त्रैविध्यम् ऊञ अनुवादेन इत्युक्ते प्रगृह्यसंज्ञायाः ऊ आदेशस्य च उद्देश्यः ऊञेव ऊञम् अनूद्य उद्दिश्य एतदुभयं विधीयत इति न तु ऊञमनूद्य ऊ आदेशः ऊ आदेशमनूद्य प्रगृह्यसंज्ञा इत्येव एवम् ऊञः ऊ इति सूत्रमधिकृत्य शेखरे विचारः वर्तते इदानीं मय ऊञो वो वा इति सूत्रम् अत्र शेखरे एवमस्ति व्याख्यानादत्र मय् प्रत्याहारः मय् इति वर्णसमाम्नायस्थः प्रत्याहारः बहुलक्षसंस्कारमूलकात् व्याख्यानात् न तु मयधातोः मकारयकारयोः पर्यायेण वकारादेशः स्यात् इत्यर्थसम्भवानुरोधेन मयगतौ इति भ्वादिगणीयो धातुः तथा सति त्रिपाद्यां पाठोऽपि अनावश्यकः अस्य सूत्रस्य गमो ह्रस्वादचि गमुट् नित्यम् इति सूत्रात् अचित्यनुवर्तते एवञ्च मयः परस्य उञ् इति निपातस्य स्थाने वकारादेशो वा स्यात् अचिपरे इति सूत्रार्थः अत्र शेखरे एवमस्ति अस्य त्रैपादिकत्वेन असिद्धत्वात् न प्लुतप्रगृह्या इत्यनेन बाधः इति किम् उक्तम् इति स्थिते विकल्पेन वकारादेशे किम् उक्तम् इति तदभावे प्रगृह्यसंज्ञायां प्रकृतिभावेन किमु उक्तम् इति च रूपद्वयम् इष्यते तत्र प्रश्नः यथा मनरिरथः इत्यादौ रोरीति रेफलोपे हसि च इत्युक्त्वे च प्राप्ते परोऽपि रेफलोपः त्रिपादिस्थत्वादसिद्धः इति कृत्वा उक्तं प्रवर्तते तथा प्रकृते किमु उक्तम् इति स्थिते पृथप्रगृह्या अजिनित्यम् इति प्रकृतिभावे अनेन सूत्रेण वकार आदेशे च युगपत् प्राप्ते असिद्धो वकारादेशः कथं स्यात् इति अत्र समाधानं मनरिरथ इत्यत्र रेफलोपेऽपि तस्य असिद्धत्वात् तत्स्थाने उत्तमं प्रवर्तत एव तथा प्रकृते वकारादेशे कृतेऽपि तस्य असिद्धत्वात् प्रकृतिभावः प्रवर्तत तावता वकारस्य नास्ति अपायः वकारादेशस्य वैकल्पिकत्वात् रूपद्वयञ्च सिद्ध्यत्येव तथा च फलतः प्रकृतिभावेन वकारादेशबाधो नास्ति इति अनन्तरं शेखरे वाक्यं नानुस्वार इति किं विति इत्यादौ प्रगृह्यसंज्ञाभावे अस्य असिद्धत्वात् इगो यणिति यणि अनुस्वारो भवत्येव इति किम् उक्तम् इति स्थिते अनेन सूत्रेण वकारादेशे किम् व उक्तम् इति जाते मोनुस्वारः मान्तस्य पदस्य हलिपरे अनुस्वारः स्यात् इति सूत्रेण किमो मकारस्य अनुस्वारः प्राप्नोति
परंतु वकारादेश सूत्रस्य त्रैपादिकत्वेन असिद्धत्वात् न अनुस्वारः किमु उ इति इत्यादौ तु उञः इति सूत्रेण प्रगृह्यत्व विकल्पनात् प्रगृह्यसंज्ञायाः अभावे यणादेशे किमु विधि इति जाते यणादेशस्य असिद्धत्वाभावात् मोनुस्वार इति सूत्रेण अनुस्वारः स्यादेव किं विधि इति एतदेव तत्र शेखरे प्रतिपादितम् अनन्तरम् ईदूतौ च सप्तम्यर्थे इति सूत्रम् अत्र शेखरे एवमारभ्यते ननु यः शिष्यते स लुप्यमानार्थाभिधायी इति न्यायेन गौरीशब्दस्य सप्तम्यर्थवृत्तित्वे अपि ईकारस्य तत्त्वाभावः अत आह ईदूदन्तमिति शब्दस्वरूपस्य विशेष्यत्वात् तदन्तविधिरिति भावः इति तस्य विशदीकरणं यदि सप्तम्यर्थे वर्तमानयोः ईदूतोः प्रगृह्यसंज्ञा स्यात् इति यथाश्रुतार्थः सूत्रस्य उच्येत तर्हि सोमो गौरी अधिश्रितः इत्यादौ गौरीशब्दावयव ईकारादेः सप्तम्यर्थवृत्तित्वाभावात् प्रगृह्यसंज्ञा न सिध्येत् तस्मात् सामान्येन शब्दस्वरूपं विशेष्यम् अध्याह्रियते ईदूतौ इति च तद्विशेषणम् विशेषणत्वात् येन विधिस्तदन्तस्य इति तदन्तविधिः तथा च ईदूतौ च सप्तम्यर्थे इति सूत्रस्य सप्तम्यर्थे विद्यमानम् ईदन्तम् ऊदन्तं शब्दस्वरूपं प्रगृह्यसंज्ञं स्यात् इत्यर्थः अनन्तरं शेखरे एवमस्ति मामकी तनू इति प्रगृह्येषु इति शब्दप्रयोगस्य पदकारैः नियमितत्वात् पदपाठे प्रगृह्यत्वफलमत्र बोध्यम् इति प्रगृह्यसंज्ञायाः प्रकृतिभावः फलं प्लुतप्रगृह्या अचिनित्यम् इत्येवं प्रकृतिभावः विधीयते तर्हि मामकी तनू इत्युदाहरणे मामकी इति सप्तम्यर्थे विद्यमानस्य ईदन्तस्य तनू इति सप्तम्यर्थे विद्यमानस्य ऊदन्तस्य च प्रगृह्यसंज्ञायां फलं नास्ति अच्परगत्व अभावात् तयोः प्रकृतिभावे तदभावेव विशेषो नास्ति मामकी तनू इति च वेदवाक्यस्थः प्रयोगः परन्तु यद्यपि मन्त्राणां संहितापाठे प्रगृह्यत्वस्य हल्परगत्वे प्रयोजनं नास्ति तथापि मन्त्राणां पदपाठे प्रयोजनमस्ति तथा हि प्रगृह्यसंज्ञात् परतः इति शब्दः प्रयोक्तव्यः इति पदपाठसम्प्रदायः तत्र इति शब्दे परे अच्परगत्वे सति प्रकृतिभावार्थं प्रगृह्यसंज्ञा एवञ्च मामकीतनू इत्यत्र यदा पदपाठः भवति तदानीं मामकी इति तनू इति इत्येवं तत्र इति शब्दयोगे सति प्रकृतिभावसिद्धिः प्रगृह्यसंज्ञायाः फलम् अनन्तरं शेखरे विद्यते ईदूतौ किम् अग्ना भवाति सप्तम्याः डादेशः तपरत्वम् असन्देहाय सप्तमीति किं धीतीमती ह्रस्वान्ताभ्यां तृतीयैकवचनस्य पूर्वसवर्णे सवर्णदीर्घः इति अग्ना भवाति इत्यादिस्थले अग्ना इति अग्निशब्दात् निप्रत्यये सुपां सुलुक् पूर्वसवर्ण इत्यादिना डा इत्यादेशे तिलोपे रूपं तत्र सप्तम्यर्थे विद्यमानत्वेपि आदन्तत्वं वर्तते न तु ईदन्तत्वम् ईदूदन्तत्व अभावात् प्रगृह्यत्वाभावे पदपाठे इति करणं नास्ति ईदूतौ इत्यत्र तपरकरणं किमर्थम् इति चेत् असन्देहार्थम् इति समाधानम् अनन्त्वादेव भिन्नकालनिवृत्तेः सिद्धिः अभेदकाः गुणाः इति सिद्धान्ताच्च तत्कालानामपि ग्रहणं सिद्ध्यत्येव धीतीमती इत्यादौ ईदन्तत्वेपि सप्तम्यर्थवृत्तित्व अभावात् प्रगृह्यसंज्ञा नास्ति पदपाठे इति करणमपि नास्ति अत्र हि धीति टा मति टा इति स्थिते सुपांसुलुक्पूर्वसवर्ण इति सूत्रेण टास्थाने पूर्वसवर्णादेशः धीति इ मति इ इदानीं सवर्णदीर्घे धीती मती सुष्टुती इत्येवम् ईकारान्तानि पदानि सिद्ध्यन्ति तत्र शेखरे वर्तते अर्थग्रहणं किमिति
न च इत्येवम् आरभ्य तत्र पूर्वपक्षः प्रतिपादितः अनन्तरं वाच्यम् इत्युक्त्वा तस्य पूर्वपक्षस्य कः अभिप्रायः इति विचार्यते। किमर्थं सूत्रे अर्थग्रहणम् इति प्रश्नस्य यदि ईदूतौ सप्तमी इति सूत्रं स्यात् तर्हि ईदूदे द्विवचनं प्रगृह्यम् इत्यत्र इव ईदन्ता ऊदन्ता च सप्तमी प्रगृह्यं स्यादिति तदर्थे सति यी पपी इत्यादावेव प्रगृह्यसंज्ञा स्यात्। तथा हि या धातोः पाधातोश्च यापोः कित् द्वे च इत्युणादिसूत्रेण ई प्रत्यये ययीः पपीः इति भवति। ततः सप्तम्यां ययी इ पपी इ इति स्थिते सवर्णदीर्घे ययी पपी इत्यत्र परादिवद्भावेन सप्तम्याः ईकारान्तत्वं सोमो गौरी अधिश्रितः इत्यादौ गौरी इत्यादेः ङेः लुप्तत्वात् ईकारान्तसप्तम्याः अभावात् प्रगृह्यत्वं न सिद्ध्येत्। अतः गौरी इत्यादावपि सिद्ध्यर्थम् अर्थग्रहणम् इति एकमुत्तरम्। परन्तु इदमुत्तरं न सम्यक्। तथा हि ईदूतौ सप्तमी प्रगृह्यम् अदसः एच्च द्विवचनम् इत्येवं लघुभूतन्यासकरणेन सिद्धे तथा अकृत्वा ईदूते द्विवचनं प्रगृह्यम् अदसो मात् ईदूतौ च सप्तम्यर्थे इति गुरुभूतन्यासकरणात् स्पष्टं ज्ञायते यत् ईदूते द्विवचनं प्रगृह्यम् अदसो मात् इत्येतत् प्रकरण अपेक्षया ईदूतौ च सप्तम्यर्थे इत्यस्य वैजात्यमस्ति इति। किञ्च ययी पपी इति ईदन्तस्य उदाहरणे सम्भवत्यपि ऊदन्तोदाहरणस्य असम्भवः सर्वथा। तस्मात् संज्ञाविधौ प्रत्ययग्रहणे न तदन्तग्रहणम् इति तदन्तग्रहणनिषेधः नात्र प्रवर्तते इति स्वीकार्यम्। तथा च ईदूतौ च ईदूतौ सप्तमी इति सूत्रकरणेऽपि ईदन्तम् ऊदन्तं यत् सप्तम्यन्तं तत् प्रगृह्यं स्यात् इत्यर्थो वक्तुं शक्यते एव। तदा सोमो गौरी अधिश्रितः इत्यादिस्थलेऽपि प्रगृह्यसंज्ञा सिद्ध्यति। एवञ्च अर्थग्रहणं किमर्थम् इति प्रश्नः तदवस्थः। तस्य उत्तरं कौमुद्याम् एवमुच्यते। वृत्तावर्थान्तरोपसङ्क्रान्ते मा भूत् वाप्यामश्वो वाप्यश्वः इति। तस्य कौमुदीवाक्यस्य शेखरे एवं व्याख्या अस्ति। वृत्ताविति अर्थग्रहणसामर्थ्यात् सप्तम्यर्थमात्रे पर्यवसन्नम् इत्यर्थेन अत्र तत्संसृष्ट आधेयार्थेऽपि वृत्तेः न दोषः इति। सूत्रे अर्थग्रहण अभावेऽपि यथा सोमो गौरी इत्यादौ प्रगृह्यसंज्ञा सिद्ध्येत् तथा ईदूदन्तं सप्तम्यन्तं प्रगृह्यम् इति सूत्रार्थः वक्तुं शक्यत इति प्रतिपादितं प्राक्। तथा च अर्थग्रहणं व्यस्तप्रयोगेषु प्रगृह्यत्वार्थं न आवश्यकं। तर्हि किमर्थम् अर्थग्रहणम् इति चेत् समासवृत्तौ स्वार्थं परित्यज्य वा उपसर्जनीकृत्य वा यदा सप्तम्यन्तं पूर्वपदम् अर्थान्तरोपसङ्क्रान्तं भवति अर्थान्तरे वर्तते तदा तत्र प्रगृह्यसंज्ञा वारणार्थम् अर्थग्रहणं। वाप्यश्वः इत्यादिस्थले पूर्वपदस्य न केवलं वापीरूपे अधिकरणे वृत्तिः किन्तु वापीरूपे अधिकरणे अश्वरूपे आधेये च वृत्तिः। तथा च अर्थान्तरोपसङ्क्रान्तं पूर्वपदं सप्तम्यन्तं वापी ङि अश्व सु इति स्थिते सुब्लुकि वापी अश्व इति जाते वापीशब्दः प्रत्ययलक्षणेन सप्तम्यन्तं तच्च यद्यपि सप्तम्यर्थे वर्तते तथापि सप्तम्यर्थमात्रे न वर्तते किन्तु समुदायार्थेऽपि वर्तते तथा च इह प्रगृह्यसंज्ञा नास्ति। अनन्तरं शेखरे वर्तते संज्ञायामिति समासे जहत्स्वार्थायां वृत्तौ पूर्वपदस्य आनर्थक्येऽपि सुप्सुपेति समासे अजहत्स्वार्थायां प्रसक्तदोषस्य उक्तरीत्येव वारणम् इति भावः इति। वाप्यश्वः इत्यत्र संज्ञायामिति सूत्रेण वा सुप्सुपा इति वा समासः। यदि संज्ञायामिति समासः तर्हि वाप्यश्वः इत्यानुपूर्वी जन्तुविशेषस्य संज्ञा। तत्र अवयवार्थ अभावात् जहत्स्वार्था वृत्तिः।
यदि सुप्सुभासमास तरी अवयवार्थसत्वात् सप्तम्यर्थवृत्तित्वात् प्राप्तायाः प्रगृह्यसंज्ञायाः वारणार्थम् अर्थग्रहणेन सप्तम्यर्थमात्रे पर्यवसन्नम् इति व्याख्यानम् आश्रयणीयम्। अनन्तरं शेखरे अस्ति गौरी अधिश्रितः इत्यत्र अधिश्रयणक्रियायामेव गौरीपदबोध्याधिकरणत्वान्वयः इति गौर्यधिकरणके लक्षणायां मानाभावः इति न तत्र दोषः इति। कश्चन आक्षेपः गौरी अधिश्रितः इत्यादौ गौरी इत्यादेः गौर्यधिकरणकः इत्यर्थः तस्य च अधिश्रितपदार्थे अधिश्रयणकर्तरि अभेदेनन्वयः तथा च गौरी अधिश्रितः इत्यादावपि सप्तम्यर्थ अधिकरणमात्रे पर्यवसन्नत्वं नास्ति किन्तु आधेयेपि उपसंक्रान्तः अर्थः तथा च अर्थग्रहणेपि कथम् ईदृशस्थले प्रगृह्यसंज्ञा इति। अत्र समाधानम् अत्र लक्षणा नास्ति तथा हि गौरी ङि इति स्थिते सुपां सुलुक् इति सूत्रेण ङेः लुकि सप्तम्यभावेऽपि यः शिष्यते स लुप्यमानार्थाभिधायी इति न्यायेन सप्तम्यर्थवृत्तित्वं गौरी इत्यस्य अस्ति। गौरीपदबोध्यः सप्तम्यर्थो यत् अधिकरणत्वं तस्य च अधिश्रितपदार्थे अधिश्रयणक्रियायां भेदेनन्वयः। अनन्तरं शेखरे वर्तते ननु संज्ञायामिति समासे वाक्येन संज्ञा अनवगमात् नित्यसमासत्वेन विग्रहः अनुचितः इति चेन्न इत्यादि। वापीङि अश्वसु इति स्थिते संज्ञायामिति सूत्रेण समासः चेत् वाप्यामश्वः इति विग्रहवाक्यं कथम् इति शङ्का। संज्ञायां समाससमानार्थकवाक्याभावात् नित्यसमाससदृशत्वमस्तु परन्तु मुख्यं नित्यसमासत्वं तत्र नास्ति। मुख्ये नित्यसमासे वृत्तिघटकपदानां पृथक् प्रयोगो नास्ति। नित्यसमाससदृशे तु पृथक् प्रयोगो भवति परन्तु संज्ञा अनवगमः इति तयोः भेदः इति समाधानम्। अनन्तरम् अणोप्रगृह्यस्य अनुनासिकः इति सूत्रम्। अत्र शेखरे अणः किं कर्तृ हर्तृ अत्र अण् पूर्वेणैव व्याख्यानात् इति वाक्यं विद्यते। अप्रगृह्यस्य अणः अवसाने परे अनुनासिको वा स्यात् इति अणोप्रगृह्यस्य अनुनासिकः इति सूत्रस्य अर्थः। अत्र अण् प्रत्याहारः पूर्वेण नकारेण परेण नकारेण प्रत्याहारश्चेत् अप्रगृह्यस्य अनुनासिकः इत्येव ब्रूयात्। अप्रगृह्यस्येति पर्युदासेन प्रगृह्यभिन्नस्य प्रगृह्यसदृशस्य ग्रहणे हलां प्रगृह्यसादृश्याभावादेव व्यावृत्तिः सिद्ध्यति। तत्र अण्ग्रहणं क्रियमाणं पूर्वेण नकारेण प्रत्याहाराश्रयणात् अचां मध्ये ऋकारादीनां व्यावृत्त्यर्थमेव भवेत् यथा कर्तृ हर्तृ इति। अनन्तरं शेखरे वाक्यमस्ति आगच्छतम् अग्नी इत्यादौ प्लुतस्य असिद्धत्वात् ततः प्रागेव यथोद्देशत्वात् प्रगृह्यत्वे जाते पश्चात् प्लुते तस्यापि अनुनासिकप्रतिबन्धार्थं पुनः संज्ञा इति नानुनासिकः इति। अयमाशयः ईदूदे द्विवचनं प्रगृह्यमिति सूत्रेण दीर्घस्य विहिता प्रगृह्यसंज्ञा आगच्छतमग्नी इत्यत्र प्लुते अभावात् अणोप्रगृह्यस्य अनुनासिक इति अनुनासिकः प्राप्नोति स कथं वार्यते इति प्रश्नः। आगच्छतमग्नी इत्यत्र दूराद्भूते च इति सूत्रेण प्लुतः ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्यसंज्ञा च युगपत् प्राप्नुतः। प्लुतस्य त्रैपादिकत्वेन असिद्धत्वात् प्रथमं प्रगृह्यसंज्ञा पश्चात् प्लुतः। प्लुते कृते प्रगृह्यत्व अभावात् अनुनासिकः प्राप्नोति। तत्र जातस्य प्लुतस्य असिद्धत्वमाश्रित्य पुनः प्रगृह्यसंज्ञा क्रियते एवम् अनुनासिको वारणीयः। एतच्च यथोद्देशं संज्ञापरिभाषम् इति पक्षे उच्यते। कार्यकालपक्षैः अणोप्रगृह्यस्य अनुनासिकः इत्यत्र उपस्थितस्य प्रगृह्यसंज्ञाविधायकवाक्यस्य प्लुतसूत्रदृष्ट्या असिद्धत्वं नास्ति अत एव अस्मिन् विषये कार्यकालपक्षः नाश्रीयते इति सिद्धान्तः।
अनन्तरं शेखरे वर्तते संज्ञायाः कार्यार्थत्वात् पुनःप्रवृत्तौ कार्यमेव बीजं स्थानिवत्त्वं तु न पृथस्थान्यलवृत्तिधर्मत्वेन अल्विधित्वात् इति आगच्छतम् अग्नि इत्यत्र दीर्घस्य प्रथमं प्रगृह्यसंज्ञा प्रवर्तते ततः प्रगृह्यसंज्ञा विशिष्टस्य तस्य स्थाने पृथः आदेशः तत्र स्थानिवदादेशः इति सूत्रेण पृथस्य प्रगृह्यसंज्ञा सिद्ध्यति तथा च पुनः संज्ञा इति स्वीकारो व्यर्थः अयुक्तश्च इत्याक्षेपः तत्र समाधानम् अत्र स्थानिवद्भावः आश्रयितुं न शक्यते कुतः पृथस्य स्थानी ईकारः तद्वृत्तिधर्मः प्रगृह्यसंज्ञा तदाश्रयं कार्यम् अप्रगृह्यस्येति अनुनासिकनिषेधः तत्र अनल्विधाविति स्थानिवद्भावनिषेधः भवति अनन्तरं शेखरे पूर्वसवर्णे कृते द्विवचनत्वं तु परादिवद्भावेन तेन तादृप्यानतिदेशेऽपि एतद्धर्मातिदेशाङ्गीकारात् अग्नि औ इति स्थिते प्रथमयोः पूर्वसवर्णः इति सूत्रेण इकार औकारयोः स्थाने पूर्वसवर्णदीर्घे अग्नि इति रूपम् इदानीम् एकादेशस्य ईकारस्य अन्तादिवच्च इति परादिवद्भावेन द्विवचनत्वम् अत्र आक्षेपः अन्तादिवच्च इत्यनेन तादृप्यं न अतिदिश्यते तदुक्तं न वा अतादृप्य आतिदेशात् इति भाष्ये अतादृप्य आतिदेशादित्यस्य च अन्तादिवर्णमात्रवृत्तिधर्म अनतिदेशादित्यर्थः प्रकृते औकारवृत्तिधर्मः द्विवचनत्वस्य प्रकृते औकारवृत्तिधर्मः द्विवचनत्वं तस्य कथमतिदेशः इति तत्र समाधानं द्विवचनस्य प्रकृते औकारवृत्तित्वेऽपि न तत् वर्णमात्रवृत्तिः धर्मः ह्रस्वत्वादयो हि वर्णमात्रवृत्तिधर्माः प्रत्ययत्व सूप्त्व द्विवचनत्वादीनां क्वचित् वर्णवृत्तित्वसम्भवेऽपि न ते वर्णमात्रवृत्तिधर्माः अत एव राम औ इत्यत्र वृद्धिरेचीति वृद्धौ रामौ इति जाते परादिवद्भावेन औकारस्य सुप्त्वात् पदत्वम् इति भाष्ये समर्थितम्